शिवे नमः चक्षुरापचुरापशुभ्यः तनुभोपसवञ्जं मे सर्वागं मध्यमेकम् रक्ति सदावेवो मयवर्च परमाध निदत्तः ॐ शान्ति शान्ति शान्तिः ॐ जास्परनिज अपलाः पुष्पजास्तपुष्पणीः बृहस्पतिर्प्रसूदास्मानवञ्चन्दगमतः फलोदकेन स्नपयामि ॐ शान्ति शान्ति शान्तिः ॐ वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तपसस्तु पादे सर्वाणि रूपाणि विदत्तलीलः नामानि कृत्वानि बोधं विदास्ते धाता भरताद्यमुदादहार शक्रप्रविद्वान् प्रतिदशसहस्रः तमेवं विद्वानमतयवोदे नान्यः अजनाय विद्यते यज्ञेन यज्ञमयसन्तु देवाः तानि दर्वाणि प्रथमान्यासन् ते हनाकं महिमानस्तजन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्भक्तम्भोतः पृथिवीरसाच्च विश्वकर्मणस्तमवर्तदादि तस्य त्वष्टावद्रुपमेति तत्पुरुषस्य विश्वमाधानमग्रे वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमधः परस्तात् तमेवं विद्वानमुदयभूति नान्यः पन्थ विद्यते यनाय प्रजापतिस्तरविकल्पे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनीम् मरीचीनां परगच्छन्ति वेदः यो देवेभ्यो आरभते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋषाय ब्राह्मये वृषं ब्राह्मं जनयन्तः देवा अग्रे दुर्ब्रुवन् यत्त्वैवं ब्राह्मणो विद्यात् तस्य देवारथं लभे ईश्वरे लक्ष्मी तपस्योः अहोरात्रे भास्वे नक्षत्राणि रूपम् अश्वरोग्राष्ट्रम् इष्टं मनिजान अमं मनिजान सर्वं मनिजान ॐ तच्चय्यारावृणः धातुं यज्ञाय धातुं यज्ञपतेः दैवीः दुःस्रत्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुवेशम् तन्नो अस्तुभ्य बलेः सञ्जगुस्परे ॐ शान्ति शान्ति शान्तिः ॐ सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हर नमः पार्वतीपतये हर हर महादेव जय बोलो गणेश महाराज की जय ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् महागणपते नमः अमृताभिषेको अस्तु सुवर्णाभिषेको अस्तु रजताभिषेको अस्तु पञ्चामृतस्नानं फलोदकस्नानं समर्पयामि स्नानानन्तरे शुद्ध आचमनं समर्पयामि ॐ भस्मलेपनं समर्पयामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमहामृतात् भस्मलेपनं समर्पयामि ॐ गन्धद्वारान् दुरादर्श नित्यमुष्ठाङ्गरीषणीम् ईश्वरीघम् सर्वभूतानां ताविहोपहवहे त्रियम् महागणपते नमः दिव्यगन्धं समर्पयामि ॐ महागणपते नमः दिव्यगन्धं समर्पयामि ॐ नूतन पुष्पाणि समर्पयामि ॐ सुमुखाय नमः ॐ मेघदन्ताय नमः ॐ गजकर्णिकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ बालचन्द्राय नमः ॐ धूमकेतवे नमः ॐ गजाननाय नमः ॐ गणाध्यक्षाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः ॐ महागणपते नमो नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि ॐ धूपमाग्रापयामि ॐ महागणपते नमो नमः नैवेद्यम् ॐ दशाङ्गं गुग्गुलं धूपं सुकृतं च मनोहरम् कपिलाघृतं नृत्यं धूपोऽयं प्रतिगृह्णामि धूपमाग्रापयामि ॐ अग्निराय हविते
नविदादे नहादा दक्षपरजरे ओम धूपमाग्रापयामि धूपं दर्शयामि नैवेद्यं पूर्वोत्सवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धूमापोषतर्षा अमृतं ब्रह्मा भवद्भुवस्वरो महागणपते नमः कदलीफलं निवेदयामि पादयोः भाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि ताम्बूलं समर्पयामि ताम्बूलार्तेन पुष्पाक्षतानि समर्पयामि नीराजनम् ॐ गणानान्त्वा गणपतिं अवामहे कविं कवीनामुपमश्रमस्तमं ज्येष्ठराजं ब्रह्मणस्पद आरुष्टन्वन्नोदविश्वेदधातनम् ॐ मेघदन्ताय विद्महे उत्तरं धीमहि तन्नो दन्ते प्रचोदयात् महागणपते नमः हरमङ्गल नीराजनं दर्शयामि रक्षां धारयामि नमस्करोमि प्रार्थयामि हर नमः पार्वती पते हर हर महादेव जय बोलो गणेश महाराज की जय। इसको बंद करें। हाँ बंद।